มาม่าधन धान्य पुत्र पौत्र धनवद्धिन सत्सन्तति कीर्तिवृद्धि स्थिरलक्ष्मी यशोभिवृद्धि शत्रुपराजयादि शताभीष्ट सिद्ध्यर्थं शीघ्रमेव मया क्रियमाण वाणिज्य क्रय विक्रय व्यापाराभिवृद्धि द्वारा विशेष धनलाभ प्राप्त्यर्थं सर्वे सर्वत्र सर्वदा दिग्विजय प्राप्त्यर्थं गृहे स्वर्ण रचित गृहोपकरण दास दासी जन विमल विज्ञानानुभव संपन्न नानाविध सेध्यानुभव सिद्ध्यर्थं समस्त पुण्यतीर्थस्थान सर्वदेवता संदर्शना योग्यता फलसिद्ध्यर्थं कृतौ।